हे स्वामिनादकरुणाकरदीनबन्धो श्री पार्वतीसमुखपङ्कज पद्मबन्धो श्रीसादिदेवगणपूजितपादपद्मा वल्ली सनाद मम देहि करावलम्बम् देवादिदेवसुतदेव गणादिनाद देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपाद देवर्षि नारदमुनीन्द्र सुगीतकीर्ते वल्ली सनादममदेहि करावलम्बम् नित्यान्नदाननिरता भाग्यप्रदानपरिपूरितभक्तकामा श्रुत्वा गमा प्रणववाच्य निजस्वरूपा वल्ली सनादममदेहि करावलम्बं क्रौञ्चा सुरेन्द्रपरिकण्डनशक्तिशूला पाषादिशस्त्रपरिमण्डित श्रीकुण्डली श्रीकुण्डलीसदृततुण्डशिकीन्द्रवाहा वल्ली सनादम मदेहि करावलम्बम् देवादिदेवरथमण्डलमद्यमेत्य देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य शुरकोटिबिरीड्यमान वल्ली सनादम मदेहि करावलम्बम्

हे वीरतारक जयामर वीरतारकजयामरबृन्दवन्द्या वल्ली करावलम्बम् मदेहि करावलम्बं पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुकर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाधा वल्ली सनादम मदेहि करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्त का सिक्त्वा तु मामम कलादरकान्तकान्त्या वल्ली सनादममदेहि करावलम्बम् सुब्रह्मण्याश्चकं पुण्यं ये पठन्ति द्विजोत्तमा ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्याश्चकमिदं कोटि पठेत् कोटिजन्मकृतपापं तक्षणादेव नश्यति